नमो नमः। भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवांसस्तनूभिर्व्यसेम देवहितं यदायुः। वेदान्तेषु जमाहुरेकपुरुषं व्याप्य स्थितं रोदसी यस्मिन्नीश्वर इत्यनन्यविषयो शब्दः यत्शब्दो यथार्थाक्षरः अन्तर्यस्य मुमुक्षुभिर्नियमित प्राणादिभिर्मृग्यते स्वस्थाणु स्थिरभक्तियोगसुलभो निःश्रेयसायस्तु वः। नीलाचलनिवासाय नित्याय परमात्मने बलभद्रसुभद्राभ्यां जगन्नाथाय ते नमः। वाराणसी श्री संपूर्णानंद संस्कृत विश्वविद्यालयस्य वेद विज्ञान व्याख्यानमालायां अन्तर्जालीय सप्तदश व्याख्यानरूप सारस्वतकर्मणि अध्यक्षं निर्वहन्त विश्वविद्यालयस्य वरेण्यकुलपति प्रोफेसर राजारामशुक्ल महोदयाः अन्ये विद्वांस आचार्याः स्वस्वस्थाने उपस्थाय अस्य व्याख्यानस्य श्रवणं कुर्वन्तः विद्वत्श्रोतृवर्गः सर्वेभ्यो मदीय नमस्कारं विज्ञापयामि। वाराणस्यां प्रतिष्ठितस्य प्रसिद्धिभाजः अस्य विश्वविद्यालयस्य अस्मिन् चर्चासत्रे भागं गृह्णानः आत्मानं गौरवान्वितं मन्ये। एतदर्थं कुलपतिवर्येभ्यः सर्वेभ्यः आचार्येभ्यः अपि च श्रोतृवर्गाय मदीयो धन्यवादः। अस्मिन् कर्मणि ज्योतिषविभागस्य यशस्वी अध्यापक मधुसूदनमिश्रस्य संयोजनम् अत्यन्तं प्रशंसार्हं सोऽपि धन्यवादम् अर्हति। अद्य व्याख्यानस्य विषयः अवचितः महर्षि पाणिनितन्त्रे भाषाविज्ञानसिद्धान्तः। विषयस्तु महान् अस्ति, तद्दृष्ट्या समयः तु सीमितो वर्तते। तर्हि कुतः प्रारम्भं करोमि तद्विषये मम चिन्ता वर्तते। संस्कृतभाषा श्लिष्टयुगात्मिका भाषा इति भाषाविद्भिः भाषाविज्ञानविद्भिः निरूपिता। युगात्मिका भाषा इति कृते वस्तुतः पृथिव्यां यावत्यः भाषाः सन्ति ताः सर्वाः भाषा प्रमुखतया चतुर्भिः विभागैः विभाज्यन्ते। काश्चन भाषाः सन्ति पृथिव्यां यत्र प्रकृतिप्रत्यययोगो न भवति, नाम पदेषु प्रकृतिप्रत्यययोगं विना ताः भाषा उच्यन्ते। तत्र योगात्मकता नास्ति, अतएव ताः भाषा भवन्ति अयोगात्मिका भाषा। यथा चाइना देशस्य भाषा, तिब्बत भाषा, जापान भाषा, थाई देशस्य भाषा। तत्र पद्धतिस्तु भिन्ना भवति, केवलं शब्दाः सन्ति। ते शब्दाः वाक्ये कुत्र स्थापिताः, प्रथमस्थाने, द्वितीयस्थाने, तृतीयस्थाने अथवा चतुर्थस्थाने, तत् निरूपयति तस्य शब्दस्य को अर्थः। नाम भवति, विशेषणं भवति, क्रिया भवति, अव्यय भवति, वा किमपि भवति। अपरं तु भवति तत्र ध्वनि नाम टोन् भवति। प्रतिशब्दस्य केचन उच्चारणध्वनयः सन्ति। आङ्ग्लभाषया उच्यते समध्वनि नाम मिड् टोन्, हाई टोन्, लो टोन्, हायर् टोन्, लोवरिङ्ग् टोन्, हायरिङ्ग् टोन्, लोवरिङ्ग् टोन् इति। तत्र प्रत्येकशब्द थाई भाषायां नैके शब्दाः पंच अर्थविशिष्टाः भवन्ति। तर्हि स्वरतः बुद्धुं शक्यते
स स शब्दः कस्य कस्य अर्थस्य वाचक इति। अपि च निपातप्रयोगेन अपि नाम सान्निध्यात् कस्यचन शब्दस्य सान्निध्ये कोऽपि निपातः यदि भवति तर्हि सोऽपि निरूपणं करोति तस्य शब्दस्य को अर्थ इति। किन्तु योगात्मिका भाषा जहाँ भवन्ति तास्तु त्रिविधा भवन्ति। पृथिव्यां सर्वाः प्रगताः भाषा योगात्मिका भाषाः भवन्ति। तत्र योगो पुनः अश्लिष्ट योगो भवति। प्रकृति प्रत्ययोः अश्लिष्ट योगः यथा तिलतण्डुलन्यायेन तिलेभ्य तण्डुलान् पृथक् कर्तुं शक्यन्ते। तद्वत् ये शब्दाः मिलित्वा वाक्यं निर्मान्ति तेषां पृथक्करणं सहजं भवति। यासु भाषासु ताः भाषा भवन्ति अश्लिष्टयोगात्मिका भाषा। पुनः सृष्टयोगात्मिका भाषा भवति संस्कृतं। ग्रीक लैटिन इत्यादयः प्राचीना भाषा। संस्कृतभाषा तो उद्भूता सर्वा आर्यभाषा। इंडो यूरोपियन फैमिली भारोपीय परिवारस्य प्रायतः सर्वाः भाषाः सृष्टयुगात्मिकाः भाषा भवन्ति यासु प्रमुखतां भजते संस्कृतभाषा। तत्र अपरिहार्यता भवति योगस्य अपरिहार्यता भवति। नाम मूल अर्थः पुनः अर्थस्य परिवर्तनं करणाय प्रत्यययोगः क्रियते। प्रकृति प्रत्यययोगेन एव शब्दस्य अर्थः सम्पाद्यते। विविध शब्दानां योगेन वाक्यस्य निर्मितिर्भवति। तत्र सृष्टयोगस्य अर्थः भवति यथा तुलना क्रियते उपमा दीयते क्षीरनिरन्यायेन। प्रकृति प्रत्यय योगस्तु क्षीरनिरन्याय योगः। तत्र क्षीरात् निरस्य पृथक्करणं तथा न सहजेन न सम्भवति। तद्वत् संस्कृतभाषायां यः योगः प्रकृति प्रत्ययोः सः क्षीरनिरन्याय योगः इति उच्यते। अपरस्तु प्रसृष्टयोगात्मिका भाषा काश्चन सन्ति पृथिव्यां येषां प्रकृति प्रत्ययोः योग एतादृशो भवति। नाम प्रकृतितः किञ्चित् नश्यते, प्रत्ययतः कश्चन भागः नाश्यते, ततः योगः क्रियते। अनेन क्रमेण यथा ग्राफ्टिंग भवति वृक्षाणां तद्वत् जायते। तः भवन्ति प्रसृष्टयोगात्मिकाः भाषाः। अस्तु तद्विषये अहं न गच्छामि। संस्कृतभाषा अश्लिष्टयुगात्मिका भाषा इति कृत्वा प्राधान्येन अस्य अयमर्थः नास्ति। तत्र उदाहरणं दातुम् अश्लिष्टयोगः न अश्लिष्टयोगविशिष्टाः शब्दाः न सन्ति इति अथवा प्रसृष्टयोगात्मिकाः शब्दाः न सन्ति इति प्राधान्येन व्यपदेशाः भवन्ति इति न्यायेन तत्र मुख्यरूपेण अधिकांशशब्दानां प्रकृतिप्रत्यययोगः सृष्टयोगो अस्ति। एतदर्थं व्याकरणस्य भूमिका महत्तरा वर्तते। विना व्याकरणं संस्कृतभाषा एकमपि पदं गन्तुम् अग्रे सरितुं न सम्भवति। अतः संस्कृतव्याकरणं तु अत्यन्तं महत्त्वपूर्णं। तदर्थं श्रूयते विना व्याकरणं वाणी व्यञ्जनं लवणं विना। यद्यपि बहुनाधिसे पठपुत्र व्याकरणं स्वजनः स्वजनो माभूत् सकलं सकलं सकृत् इति। नाम व्याकरण ज्ञानं विना संस्कृते पाठवम् असम्भवम्। एकमपि पदम् एकमपि वाक्यं वक्तुम् असम्भवं भवति। अधुना अस्माभिः द्रष्टव्यं संस्कृतभाषायाम् अथवा भारतवर्षे किं भाषाविज्ञानं नासीत् इति। प्राचीनभारते भाषाविज्ञानस्य अवश्यमेव स्थितिः आसीत्, किन्तु भिन्ननाम्ना अस्माभिः तत्तद्विज्ञानं ज्ञातं। यथा इदानीन्तनसमये ध्वनिविज्ञानम् इति यत् उच्यते, ध्वनिविज्ञानस्य ये विषयाः अधुना पठ्यन्ते विचार्यन्ते, तेषु विषयेषु केचन विषयाः शिक्षा नामक वेदांगे अवश्यमेव सन्ति। शिक्षा वेदांगे
वेदोक्तमंत्राणां ध्वनीनां शुद्धम् उच्चारणार्थं ह्रस्व दीर्घ पृथक् क्रमेण पुनः सस्वरम् उदात्त अनुदात्त स्वरित प्रत्यय इत्यादि क्रमेण पुनः अनुनासिक रंगवर्ण इत्यादीनाम् उच्चारणार्थं पुनः केन प्रकारेण वैदिकमन्त्रस्य उच्चारणेन गुणाः भवन्ति दोषाः भवन्ति तदर्थं प्राचीन साहित्ये अस्माभिः शिक्षाग्रन्थः दृश्यते। वस्तुतः प्राचीनभारतस्य शिक्षाग्रन्थाः भवन्ति आधुनिकध्वनिविज्ञानस्य पूर्वरूपं। तथैव रूपविज्ञानं वस्तुतः अधुना पाणिनिव्याकरणवत् रूपविज्ञानविषये तादृशग्रन्थ नोपलभ्यते, किन्तु प्रातिशाख्यग्रन्थेषु समासः आलोच्यन्ते, सन्धयः आलोच्यन्ते, विविधध्वनीनाम् उच्चारणविषये आलोचना अस्ति, विशेषतः सन्धीनां विषये बहु आलोचना वर्तते। अधुना पाणिनिव्याकरणे अस्माभिः पञ्चसन्धिप्रकरणं दृश्यते, केवलं पञ्चसन्धयः, किन्तु प्रातिशाख्यस्य अनुध्यानेन प्रातिशाख्यानाम् अनुध्यानेन दृश्यते तत्र नैकप्रकारकः सन्धयः तत्र आलोचिताः सन्ति। पुनः समासः विविधसमासानामपि तत्र अस्ति, किन्तु कृदन्त तद्धित सलन्त जङ्गन्त सुबन्त इत्यादीनां रूपनिर्माणस्य विधानं प्रातिशाख्ये न प्राप्यते। तर्हि सीमितपरिसरे प्रातिशाख्यग्रन्थे व्याकरणमपि आलोच्यते। अर्थविज्ञानम् आधुनिकभाषाशास्त्रस्य अपरः विभागः अस्ति, अपरम् अङ्गं भवति वाक्यविज्ञानं, सिण्टाक्स् इति। अर्थविज्ञानं वस्तुतः निरुक्तस्य उद्देश्यं किमस्ति? निरुक्तस्य उद्देश्यमस्ति कः वैदिकशब्दः कथं तथा उच्यते, निरुक्तिमुखेन तस्य अर्थपरिष्कारः निरुक्तग्रन्थस्य उद्देश्यं। वस्तुतः तत्र अर्थविज्ञानस्य कृते निरुक्तग्रन्थाः एव प्रमाणं भवन्ति। तर्हि आधुनिकसमये यत् भाषाविज्ञानम् अस्माभिः पठितं भवति, आधुनिकभाषाविज्ञानस्य आयुः बहु दीर्घं नास्ति। प्रायतः 500-200 पूर्वम् आधुनिकभाषाविज्ञानस्य सृष्टिः। सा तु सृष्टिः संस्कृतप्रेरणया वक्तुं शक्यते। 1886 ख्रीष्टाब्दे यदा सार् विलियम् जोन्स् महोदयः कल्कत्ता उच्चन्यायालयस्य विचारपतित्वेन आसीत्, स विद्वान् विचारपतिः तत्र अनुसन्धानद्वारा ज्ञातवन्तः यत् संस्कृतभाषया सह ग्रीक् लैटिन् आदि प्राचीनभाषाणां बहु सामञ्जस्यं वर्तते। ध्वनिगतसामञ्जस्यम्, अर्थगतसामञ्जस्यम्, उच्चारणगतसामञ्जस्यं, वाक्यविन्यासस्य सामञ्जस्यं। तर्हि तेन अनुसन्धानं कृतं। तस्य प्रेरणया अपरेपि भाषाविदः अनुसन्धानं कृतवन्तः। सर्वप्रथमं जर्मन् देशे, ततः परं फ्रान्स् देशे, ततः परं इंग्लैंड देशे, ततः परं अमेरिका देशे भाषाविज्ञानस्य महत्ता विस्तारिता। अत्यंत वैज्ञानिकपद्धत्या भाषाविज्ञानस्य अध्ययनं तत्र प्रारब्धं विकसितम्। आधुनिकभाषाविज्ञानं वस्तुतः ध्वनिविज्ञानं, रूपविज्ञानं और वाक्यविज्ञानं, अर्थविज्ञानमिति 4 अंगानि आधुनिकभाषाविज्ञानस्य भवन्ति। तत्र ध्वनिविज्ञाने ध्वनिनाम् उत्पत्तिः, तेषां सञ्चरणं, तेषां श्रवणं, पुनः ध्वनेः भेदः,
तेषां वर्गीकरणं, ध्वनीनां परिवर्तनम् इत्यादि विषयाः तत्र आलोचिताः भवन्ति। रूपविज्ञानं नाम शब्दरूपनिर्माणं, रूपं नाम पदनिर्माणं, पदविज्ञानमिति उच्यते। पदविज्ञाने पदानि कथं निर्मीयन्ते, मूलधातुतः प्रत्यययोगेन, मूलशब्दतः अथवा प्रातिपदिकतः प्रत्यययोगेन कया पद्धत्या कस्मिन् कस्मिन् अर्थे कस्मिन् परिसरे पदानि निर्मीयन्ते, तत्र पदानि कति विधानि सन्ति इत्यादि विषयाः तत्र पदविज्ञाने आलोच्यन्ते। वाक्यविज्ञाने वाक्यस्य वैज्ञानिकम् अध्ययनं क्रियते। किं नाम वाक्यं, वाक्यस्य परिभाषा, वाक्यं कतिविधं, पुनः वाक्यस्य निर्माणशैल्या प्रभेदः इत्यादि नैके विषयाः वाक्यविज्ञाने आलोच्यन्ते। अर्थविज्ञानं तु अर्थविषयकं वैज्ञानिकं ज्ञानं भवति। अर्थविज्ञानं विज्ञानं कोऽपि विषयः विज्ञानं पदवाच्यं कथं भवति। आधुनिकसमये विज्ञानस्य महती श्रद्धा भवति। अधुना विज्ञानबलेन वयमपि अत्र विज्ञानस्य कार्यं पश्यामः। अधुना दूरस्था अपि वयं परस्परं सम्बोधयितुं क्षमाः। अत्र विज्ञानस्य कार्यं भवति। विज्ञानं सदैव कार्यकारणरूपं भवति। नाम कोऽपि सिद्धान्तः परीक्षाबलेन सम्पूर्णं फलयुक्तं भवति। विना परीक्षया तत्र कोऽपि सिद्धान्तः ग्रहीतुं न शक्यते। तर्हि अधुना समग्रपृथिव्यां विज्ञानस्य जयकारो भवति। तर्हि भाषाविज्ञानमपि वैज्ञानिकपद्धत्या तस्य अध्ययनं क्रियते। भाषाविज्ञानं व्याकरणमपि विज्ञानसम्मतं, किन्तु भाषाविज्ञानं व्याकरणम् इत्यनयोर्मध्ये केचन भेदाः सन्ति। तत्र शैलीगतभेदाः सन्ति, तत्र स्वरूपभेदाः सन्ति। तत्तु अस्माभिः किञ्चित् ज्ञातव्यं। तर्हि व्याकरणेभ्यः भाषाविज्ञानं कथं भिद्यते। व्याकरणं वस्तुतः काश्चन समानताः सन्ति व्याकरणभाषाविज्ञानयोर्मध्ये। यथा भाषाविज्ञानं व्याकरणं च साक्षात् भाषाणाम् अध्ययनं कुर्वन्ति। प्रथमं साम्यं, सूक्ष्मतम अंशस्य भाषाणां सूक्ष्मतम अंशानां प्रतिपादनं क्रियते उभयोः। साधुत्वोपरि उभयं बलं ददाति। भाषायाः परिष्कारः यथार्थज्ञानमपि उभयविद्ययोः लक्ष्यं भवति। भाषाणां सर्वाङ्गीणविवेचनमपि व्याकरणस्य आभिमुख्यं भवति। सत्स्वपि विविधेषु साम्येषु वैषम्यानि बहूनि सन्ति। वैषम्यानि यथा भाषाविज्ञानं व्याकरणं नास्ति, तत्तु व्याकरणस्य व्याकरणमिति वक्तुं शक्यते। व्याकरणशास्त्रं सिद्धरूपं प्रस्तौति, नाम सिद्धरूपस्य विवेचनं करोति। तत्र इदं किम् इति प्रश्नस्य उत्तरं ददाति। इदं कथं जायते इति प्रश्नस्य उत्तरं तत्र नास्ति। यथा झलां झस् झसि इति सूत्रं भवति। पाणिनिना सूत्रं प्रदत्तं वर्तते। झलन्तानां वर्णानां झस् वर्णे परतः सति जस् आदेशो भवति। भवत्येव, कथं भवति इति तस्य उत्तरं नास्ति। अथवा ष्टुना ष्टुः इति सूत्रं पश्यतु। ष्टुना स्तोः दन्त्येश तवर्गाणां मूर्धनेश टवर्गिण संयोगेन तत्र ष्टुत्वं जायते। मूर्धनेश
टवर्गीयवर्णाः आदेशाः भवन्ति, किन्तु कथं भवति तादृश उत्तरं व्याकरणशास्त्रं न ददाति। किन्तु भाषाविज्ञाने तस्य उत्तरम् अनुसन्धातुं शक्यते। भाषाविज्ञानपद्धत्या तस्य उत्तरम् एवं भवति, यदा अस्माभिः उच्चार्यते तर्हि ध्वन्योर्मध्ये कश्चन सान्निध्यम् अस्ति। एकः ध्वनिः अपरध्वनितुलनया बलवत्तरः अस्ति। तर्हि जस्तु बलवत्तरध्वनिः स तु पार्श्ववर्ती दुर्बलध्वनिं स्वैव कारयति, समीकरणं कारयति, समीकृतं कारयति। एतत्तु समीकरणम्, एतत्तु स्वाभाविकं भवति ध्वनिविज्ञानस्य। तर्हि अनेन क्रमेण अनेन प्रकारेण भाषाविज्ञानस्य पार्श्वे कथं तथा भवति इति उत्तरं प्राप्यते। किन्तु व्याकरणशास्त्रस्य यत् उत्तरम् अस्ति, व्याकरणशास्त्रं केवलम् इदं भवति इति वदति, कार्यकारणसम्बन्धः तत्र कदाचित् न प्राप्यते व्याकरणशास्त्रे। भाषाविज्ञानं कस्याचन एकस्या भाषया न सम्भवति, एकस्या भाषया व्याकरणं सम्भवति। भाषाविज्ञानं तु सामान्यं भवति। सर्वासां भाषाणां यद्यद् व्याकरणानि वर्तन्ते तासां व्याकरणानाम् आधारेण सामान्यभावेन प्रस्तुतिः क्रियते भाषाविज्ञानस्य। व्याकरणं यदि शरीरं भवति, भाषाविज्ञानं नेत्रमिव भवति। व्याकरणशास्त्रं यत् कार्यं करोति तस्य परीक्षणं, निरीक्षणं, विश्लेषणं च भाषाविज्ञानमाध्यमेन कर्तुं शक्यते। व्याकरणशास्त्रं तु वर्णनप्रधानं, तत्र विवरणात्मकता अस्ति। भाषाविज्ञानं व्याख्यात्मकं, विश्लेषणात्मकं। व्याकरणशास्त्रम् एककालिकं प्राप्यते, किन्तु पाणिनिव्याकरणं तु एककालिकं नास्ति। तत्र वैदिकभाषा अपि आलोचिता, लौकिकभाषा अपि आलोचिता। अनया दृष्ट्या इदम् ऐतिहासिकभाषाविज्ञानपरिसरे एव योजयितुं शक्यते। ऐतिहासिकभाषाविज्ञानं वस्तुतः भाषाया आनुपूर्विकम् अध्ययनं करोति, इतिहासम् अध्ययनं करोति। इतिहासः नाम किं? पूर्वकाले कथम् आसीत्, ततः पूर्वं कथम् आसीत्, अधुना कथम् अस्ति, किं परिवर्तनं जातं, भाषायाः विकासः ध्वनिदृष्ट्या, रूपदृष्ट्या, वाक्यदृष्ट्या, अर्थदृष्ट्या कथं जातं, विकासः जातः, तद्विषयकं यदि सा पद्धतिः अनुसृयते तत्तु सा तु ऐतिहासिकपद्धतिर्भवति। अनया दृष्ट्या भाषा व्याकरणशास्त्रं, पाणिनीयव्याकरणम् ऐतिहासिकतत्त्वस्य आलोचनं करोति, किन्तु साधारणतया व्याकरणं तु केवलं समकालिकं व्याकरणं भवति, एककालिकं व्याकरणं भवति। एककालिक स्वरूपं भाषाया निर्धारयति। इदमपि उच्यते व्याकरणं तु प्राचीनतावादी, तत्र रूढिवादो अस्ति, किन्तु भाषाविज्ञानं नवीनतावादी, प्रगतिवादी, विकासवादी। तत्र संस्कृतभाषा केवलं शुद्धरूपस्य एव आलोचनां करोति, न तु अशुद्धरूपस्य। तर्हि पतञ्जलिना अपि अस्मिन् प्रसङ्गे आलोचितं पस्पशान्निके एकैकस्य शब्दस्य बहवो अपभ्रंशाः। तर्हि अपभ्रंशानां ज्ञानेन अपि शुद्धशब्दाः निष्कासयितुं शक्यन्ते। शुद्धशब्दानां ज्ञानेन अपि अपभ्रंशशब्दाः के तेषामपि निष्कासनं सम्भवति। तर्हि कया पद्धत्या अस्माभिः करणीयं? शुद्धशब्दानां, यतोहि एकैकस्य शब्दस्य बहवो अपभ्रंशाः। शुद्धशब्दाः कस्याञ्चित् भाषायाम् अल्प्यांशः सन्ति, अपभ्रष्टशब्दाः अनेकाः सन्ति। तदर्थं शुद्धशब्दानामेव ज्ञानं। तर्हि व्याकरणं सदैव परिष्कृतभाषाया एव अन्वाख्यानं करोति, न तु अपरिष्कृतभाषाया। किन्तु भाषाविज्ञानं भाषा सिद्धा भवतु, असिद्धा भवतु, शुद्धा भवतु, अशुद्धा भवतु, प्राकृतं भवतु, अपभ्रष्ट भाषा भवतु, ग्राम्यजनस्य भाषा भवतु,
स्लाङ्ग्स् भवतु आङ्ग्लभाषया तथा अश्लीलभाषा भवतु सर्वासामेव भाषाणां तत्त्वम् आहरति। नाम तदर्थं केवलं शुद्धभाषाया अध्ययनं न क्रियते। अनया दृष्ट्या भाषाविज्ञानं व्याकरणस्य व्याकरणं भवितुम् अर्हति। व्याकरणे ये नियमाः तत्तत् भाषाणां कृते रचिताः तेषामेव नियमानां दार्शनिकं वैज्ञानिकं च अध्ययनं विश्लेषणं च करोति। व्याकरणं सदैव भाषाविज्ञानस्य अनुगमनं करोति। भाषाविज्ञानद्वारा यानि तत्त्वानि निर्दिष्टानि भवन्ति व्याकरणं तत्तत्त्वम् अनुसरति। अस्माभिः दृश्यते स एव संस्कृतशब्दः सत्यं। सत्यमिति शब्दः पालीभाषायां सच्च इति, हिन्दीभाषायां सच इति, घृत इति शब्द हिन्दीभाषायां घी, ओडियाभाषायां घिय इति। तर्हि संस्कृतव्याकरणं केवलं घृतस्य आलोचनं करोति, सत्यस्य आलोचनं करोति, न तु सच इत्यस्य न तु घी इत्यस्य। तस्य रूपस्य अपभ्रष्ट रूपस्य अध्ययनार्थं हिन्दीभाषया व्याकरणमेव आवश्यकं, न तु संस्कृतव्याकरणं। तत्र भाषाविज्ञानव्याकरणयोर्मध्ये विवेच्य विषयाणामपि पार्थक्यम् अस्ति। व्याकरणस्य मुख्यविषयाः भवन्ति शब्दरूपसाधनं, वाक्यविन्यासः, वाक्यप्रयोगशिक्षणं। किन्तु भाषाविज्ञाने ध्वनिविज्ञानम्, अर्थविज्ञानं, भाषाणाम् ऐतिहासिकविकासस्य अध्ययनं, विभिन्नभाषाणां तुलनात्मक अध्ययनं, विविधलिपयः, कोशविज्ञानं, मनोविज्ञानं, समाजविज्ञानं, भूभाषाविज्ञानम् इत्यादि नैके विषयाः अधुना आलोचिताः भवन्ति। अनया दृष्ट्या भाषाविज्ञानं तु एकं सामान्यं विज्ञानात्मकं विश्लेषणात्मकम् अध्ययनं व्याकरणानां। तर्हि मया अस्मिन् प्रसङ्गे केवलं व्याकरणस्य का दृष्टिः, भाषाविज्ञानस्य का दृष्टिः, अस्मिन् विषये मया किञ्चित् आलोचितम्। अस्तु, अस्माकं यः विषयः अस्ति किञ्चित् सिंहावलोकनं कुर्मः। पाणिनीयतन्त्रे भाषाविज्ञानसिद्धान्तः। पाणिनीयतन्त्रमिति अस्माभिः किं बुध्यते? पाणिनितन्त्रे वस्तुतः विषयः अस्ति पाणिनितन्त्रे। पाणिनितन्त्रं नाम किं? पाणिनितन्त्रं नाम पाणिनिवाङ्मयं तु षड्विधं वर्तते। पाणिनिवाङ्मयं तत्र पाणिनिना स्वयं सूत्राणि प्रणीतानि। तर्हि सूत्रसाहित्यं भवति प्रथमप्रकारः। द्वितीयप्रकारः अस्ति सूत्राणाम् उपरि उक्तानुक्तदुरुक्तकरत्वं, दुरुक्तचिन्तनपरकं, संशोधनात्मकं यत् साहित्यं तत्तु वार्तिकसाहित्यं। तर्हि द्वितीयप्रकारः अस्ति वार्तिकसाहित्यं। वार्तिकसाहित्यस्य द्वितीयप्रकारता। तृतीयप्रकारता अस्ति सूत्रवार्तिकयोः जुगपथविश्लेषणं। जुगपथ अध्ययनं कृत्वा तत्र विचारः दीयते प्रदीयते। भाष्यसाहित्यं वस्तुतः एकमेव भाष्यम् अधुना पाणिनिसाहित्ये परिदृष्टं, तत्तु महाभाष्यं पतञ्जलिना रचितं। वार्तिकसाहित्यस्य प्रमुख वार्तिककारः भवति कात्यायनः, किन्तु महाभाष्यात् प्रतीयते यत् महाभाष्ये यानि वार्तिकानि उपलभ्यन्ते तत्र पञ्चवार्तिककाराः तत्र सन्ति, किन्तु मुख्यरूपेण अधिकसंख्यकानि वार्तिकानि कात्यायननिर्मितानि सन्ति। तर्हि सूत्रसाहित्यं, वार्तिकसाहित्यं, भाष्यसाहित्यं, तदनन्तरं वृत्तिसाहित्यं। वस्तुतः भाष्यं पठित्वा अस्माभिः सूत्रार्थज्ञानं न भवति। महाभाष्ये सर्वेषां सूत्राणां व्याख्यानं नास्ति। येषु सूत्रेषु येषां सूत्राणाम् उपरि व्याख्यानम् अस्ति स तु तद्व्याख्यानं तु केवलम् अत्यन्तप्रगतं व्याख्यानं। तत्र दृष्टिस्तु भिन्ना भवति। केवलं
यत्र संशय अस्ति तत्तत् संशयस्य छेदनं विस्तारः तत्र विविधपक्षाणाम् आलोचनं भाष्ये वर्तते। किन्तु पाणिनिसूत्राणां यथार्थव्याख्यानं तदर्थं भाष्यं तु प्रकृतग्रन्थः नास्ति। तदर्थं पाणिनेः सूत्राणाम् उपरि नैके वृत्तिग्रन्थाः वृत्तिग्रन्थाः रचिताः। अधुना उपलब्धासु वृत्तिषु काशिकावृत्तिः श्रेष्ठा वर्तते। जयादित्य वामनाभ्यां विरचिता इयं वृत्तिः। अपराः अपि वृत्तयः सन्ति। भाषावृत्तिरपि अस्ति, सम्पूर्णा वर्तते। पाणिनेः काशिकावृत्तितः पूर्वमपि नैकाः वृत्तयः सन्ति। सूत्रार्थप्रधानग्रन्थवृत्तिः इति कैवटस्य वचनं, यस्मिन् ग्रन्थे पाणिनिसूत्राणाम् अर्थप्राधान्यं दीयते। नाम सूत्रार्थप्रधानव्याख्या। सूत्रार्थप्राधान्यं नाम पदच्छेदः। सूत्रं तु संहिता आकारेण प्राप्यते, तर्हि तेषां पदच्छेदः, प्रतिपदस्य अर्थपदार्थज्ञानं, पदार्थोक्ति, पदानां यदि समस्तपदानि सन्ति सूत्रेषु तेषां विग्रहवाक्यकथनं। यतोहि विग्रहवाक्यद्वारा एव तस्य शब्दस्य अर्थपरिष्कारः कर्तुं शक्यते। विग्रह पुनः अनुवृत्ति पूर्वसूत्रेभ्यो के सूत्रांशाः तत्र अनुवृत्ताः सन्ति, तेषामपि तत्र उपस्थितिः, अधिकारचिन्ता, पुनः उदाहरणं, प्रतिसूत्रं लक्ष्यलक्षण व्याकरणं। सूत्रं तु लक्ष्यं भवति, सूत्रं तु लक्षणं भवति। किमर्थं तत् लक्षणं, कुत्र प्रयोगः भवति, कः एव शब्दः स तेन सूत्रेण आक्षिप्यते, निरूप्यते, तत्र साध्यते, तदेव लक्ष्यं भवति। तर्हि उदाहरणं, पुनः तत् सूत्रं कुत्र प्रवर्तते इति लक्ष्यं, कुत्र न प्रवर्तते प्रत्युदाहरणम्। एतद् विहाय यदि कश्चन पूर्वपक्षः स्य प्रश्नः सम्भाव्यते तस्यापि परिष्कारः, तर्हि एतत् समुचितं व्याख्यानं भवति। तर्हि यदा अस्माभिः कश्चन वृत्तिग्रन्थः अवलोक्यते तत्र एतानि सर्वाणि तत्र उपलब्धानि भवन्ति। मनसि वृत्तिग्रन्थं पठित्वा मनसि आनन्दो जायते, यतोहि मया इदं सूत्रं पूर्णतया अवबुद्धं वृत्तिं दृष्ट्वा वृत्तिम् अवगाह्यं। तर्हि वृत्तिसाहित्यं भवति। पाणिनिव्याकरणस्य वस्तुतः अवबोधनार्थं वृत्तिसाहित्यं भवति प्रकृष्टं साधनं वृत्तिसाहित्यं। किन्तु परवर्तीकाले किमर्थं एतानि सूत्राणि पाणिनिना किमर्थं रचितानि, तत्र प्रतिसूत्रं किम् अभिलक्ष्यं भवति, कोऽपि शब्दः मनसि तस्य भवति। तत्र सूत्रेषु प्रकृतयः निर्दिष्टा, प्रत्यया निर्दिष्टा, परिवेशोऽपि निर्दिष्टः। तेषां संयोजनं कृत्वा सिद्धरूपं कथं निर्मीयते, तत्तु शब्दसाधनं। परवर्तीकाले बौद्धवैयाकरणः रूपावतारग्रन्थ धर्मकीर्तिना, ततः परं प्रक्रियाकौमुदी ग्रन्थ रामचन्द्रेण, ततः परं सिद्धान्तकौमुदी ग्रन्थ षोडशशताब्द्यां वरेण्यवैयाकरणेन भट्टोजीदीक्षितेन, ततः परमपि नैके प्रकरणग्रन्थाः, शब्दसाधनग्रन्थाः लिखिताः सन्ति। तर्हि तत्साहित्यमपि अत्यन्तम् आवश्यकम्। अधुनातनसमये अधुना सर्वत्र सिद्धान्तकौमुदी पाठ्यते विश्वविद्यालयेषु, महाविद्यालयेषु, न तु पाणिनीयः अष्टाध्यायी। प्राचीनगुरुकुलेषु अष्टाध्यायी पाठ अधुनापि प्रवर्तितः भवति। काशिकावृत्ति संहिता अष्टाध्यायी। वस्तुतः अष्टाध्यायी वार्तिकानि, महाभाष्यं, काशिकावृत्ति एतत् सम्भूय प्राचीनं व्याकरणमिति उच्यते। किन्तु सिद्धान्तकौमुदी कालतः आरभ्य ये प्रकरणग्रन्थाः आलोचितं, प्रकरणग्रन्थाः पुनः वाक्यपद्यमपि प्राचीनग्रन्थः अस्ति, प्राचीनव्याकरणमस्ति। तर्हि
भट्टोजी दीक्षिततः आरभ्य परवर्ती समये जे ग्रन्था व्याकरणशास्त्रे पाणिनीयतन्त्रे प्रसिद्धा तत्सर्वं नव्यव्याकरणमिति उच्यते। एतानि विहाय अपरः कश्चन महान् विभागो अस्ति, स तु सिद्धान्तग्रन्थः। सिद्धान्त केवलं शब्दाः प्रयुज्यन्ते, किन्तु किं नाम वाक्यं, को नाम शब्दः, शब्दस्य उत्पत्तिर्कथं जाता, किमर्थं शब्द उच्यते इत्यादि जे विषयाः, पुनः कः धातुः, कः प्रत्ययः, किं लिङ्गं, कः निपातः इत्यादि जे विषयाः, नाम तत्र सिद्धान्तरूपेण शाब्दबोध अथवा स्फुटः वाक्यस्य पदस्य ध्वनिनां यत् सैद्धान्तिकपक्षः, यः सैद्धान्तिकपक्षः अस्ति तेषां विषये यः ग्रन्थः अस्मान् प्रचोदयति ते ग्रन्थाः भवन्ति सिद्धान्तग्रन्थाः। सिद्धान्तसाहित्ये प्रमुखो अस्ति भर्तृहरिणा रचितं वाक्यपदीयं, कौण्डभट्टस्य भूषणग्रन्थ, बृहद्भूषण सारग्रन्थ, नागेशभट्टस्य मञ्जूषाग्रन्थः, जगदीशस्य शब्दशक्तिप्रकाशिका, अन्ये च ग्रन्थाः सन्ति। एतत् समुदितं वस्तुतः भवति पाणिनीयं तन्त्रं। तर्हि पाणिनीयतन्त्रे भाषाविज्ञानसिद्धान्तः इति यः विषयः, केचन सिद्धान्ताः पाणिनीसूत्रेषु प्राप्यन्ते, केचन सिद्धान्ताः वार्तिकेषु प्राप्यन्ते, केषाञ्चन सिद्धान्तानां विकासः परवर्ती समये सिद्धान्तग्रन्थेषु दृश्यते। तर्हि प्रक्रियाग्रन्थेषु अपि प्राप्यते। मया स्थालीपुलाकनायेन अत्र यतोहि समयः क्रमशः अवसीयते, तदर्थं स्थालीपुलाकनायेन केचन बिन्दवः मया अत्र स्पृश्यन्ते। यथा प्रथमं पाणिनिः भवति कश्चन सोशियोलिङ्ग्विस्ट् मया उच्यते। सोशियोलिङ्ग्विस्ट् इति किं? तत्र समाजभाषाविज्ञानी नाम यदा पाणिनिना सूत्राणि रचितानि, ततः पूर्वं सः किं कृतवान्? ततः पूर्वं भारतवर्षे व्याकरणस्य सुदीर्घपरम्परा आसीत्। नाम यथा मया उक्तं, ध्वनिविज्ञानस्य प्रतिशाख्याणां, पुनः शिक्षाग्रन्थानां, निरुक्ति ग्रन्थानां काचन परम्परा आसीत्। केनचन ऐतिहासिकेन उक्तमस्ति, पाणिनेः पूर्वं 64 भाषाविज्ञानिनः भारतवर्षे आसन्। तर्हि तेषां सर्वेषां जे यानि अवदानानि पूर्वम् आसन्, तेषाम् अवधानेभ्य प्रमुखानि अवचित्य पाणिनिना स्वकीयं व्याकरणं रचितं। पुनः व्याकरण स तु उदीच्य व्याकरण आसीत्, नाम नॉर्दर्न ग्रामरियन्। तस्य इतिहासः वदति, स तु सलातुराभिजान आसीत्। सलातुरे तस्य पूर्वपुरुषः अभिजना, सलातुराभिजान नाम सलातुर वास्तव्य आसीत् तस्य पूर्वपुरुषः। स तु कौशाम्बीनगरे स्वकीयं वासस्थानं कृतवान्। तर्हि स तु नर्दन् नाम उदीच्य व्याकरण आसीत्। अन्तः प्रमाणतः अन्तःसाक्षात् अनुमीयते यत् कात्यायन तु दाक्षिणात्य आसीत्, पतञ्जलि तु प्राच्यव्याकरण आसीत्। तर्हि व्याकरणशास्त्ररचनायाः पूर्वं पाणिनिना विविध नाम उत्तरदिशायां
पूर्वदिशायां दक्षिणदिशायां भारतवर्षस्य सर्वत्र भ्रमणं कृतं। भ्रमणं कृत्वा तत्तत् स्थानेषु विविध प्रतिशाख्यानि विविध शिक्षाग्रन्थाः अपरे भाषाविज्ञानस्य व्याकरणस्य वा मूलरूपेण भाषा सम्बन्धी ग्रन्थानाम् अनुध्यानं कृतं स्यात्। पुनः तस्य व्याकरणस्य लक्ष्यविषयाः के सन्ति। लक्ष्यविषयाः सन्ति विविधशब्दाः। ते शब्दाः कुतः संगृहीताः। ते शब्दाः संस्कृतभाषिणां पक्षतः भाषिभ्यः एव संगृहीताः। तर्हि संस्कृतभाषायाः ये शब्दाः सन्ति स तु तस्य तेषां परिसरस्तु व्यापको वर्तते। तत्र प्राचीनभारते समसामयिकभारते शिक्षाव्यवस्था, तत्र जीविका कृषिव्यवस्था, पण्यं वाणिज्यं कला आचारः विचारः इत्यादि नैके विषयाः। तत्र परिपाटी वेशभूषा गृहनिर्माणशैली इत्यादि प्रतिदिनं सामाजिकजीवने अस्माभिः यत्र यत्र अस्माकं प्रयोगः भवति भाषायाः तत् सर्वेषु विभागेषु शब्दानां सङ्ग्रहः तेन कृतः। तर्हि अत्यन्त निष्ठापररूपेण स तु शब्दानां सङ्ग्रहः कृतवान् आसीत्। तत्र सन्देहो नास्ति। महती सूक्ष्मेक्षिका वर्तते सूत्रकारस्य। काशिकावृत्तौ इयं पङ्क्तिः प्राप्यते। महती सूक्ष्मेक्षिका वर्तते सूत्रकारस्य। यतोहि कुत्रचित् मया अधुना न स्मर्यते, कुत्रचित् स्वरे भेदः स दर्शयति। यदि स एव शब्दः कस्याश्चन नद्याः एकपार्श्वे स एव शब्दः भिन्नस्वरविशिष्टः, अपरपार्श्वे भिन्नस्वरविशिष्टः, एवम् अभिलक्ष्य काशिकावृत्तौ वृत्तिकारः वदति महती सूक्ष्मेक्षिका सूत्रकारस्य। नाम पाणिनिना अतिसूक्ष्मं निरूपितं यत् स एव शब्दः तस्यैव शब्दस्य कः स्वरविधिः, अस्मिन् पार्श्वे नद्याः अपरपार्श्वे कः विधिः। एतत्तु केवलम् एकम् उदाहरणं। तद्वत् नैकेषां शब्दानां सर्वेषां शब्दानां यत् सङ्ग्रहः तेन कृतः आदौ स तु कश्चन भाषाविज्ञानिवत् सङ्ग्रहं करोति। भाषाविज्ञानिवत् नाम समाजभाषाविज्ञानम् अधुना भाषाविज्ञानस्य एकः प्रकारो भवति। तत्र समाजभाषाविज्ञाने यत् समाजभाषाविज्ञाने भवति, समाजे भाषायाः कः सम्पर्कः तद्विषये स तु अवहितः सन् स्वकीयं सिद्धान्तं नयति, स्वकीयम् अनुसन्धानं करोति, स्वकीयं मतं ददाति। तद्वत् पाणिनिनापि कृतं। तर्हि मम दृष्ट्या स तु अत्यन्त प्राचीनकाले स तु अत्यन्त सिद्ध आसीत्। किं समाजभाषाविज्ञानी। अपरं मया किञ्चित् पूर्वम् उक्तमस्ति यत् स तु ऐतिहासिकदृष्ट्या भाषाणाम् अध्ययनं कृतवान्। यतोहि व्याकरणशास्त्रं केवलम् एककालिकभाषाया अध्ययनं करोति। यदि अधुना कश्चन हिन्दीभाषाया व्याकरणं लिखिष्यति स तु केवलम् अधुनातनप्रचलित हिन्दीभाषाया व्याकरणं भवति तस्य ध्येयं, न तु प्राचीनहिन्दी। 500 वर्षेभ्यः पूर्वं हिन्दीभाषायाः का स्थितिः तद्विषये सा चिन्तां न करोति। किन्तु भाषा लौकिकी वैदिकी, तत्र महाभाष्ये केषां शब्दानां लौकिकानां वैदिकानां च महाभाष्ये प्राप्यते। तर्हि वैदिकशब्दानां लौकिकशब्दानां च युगपत् स अनुध्यानं करोति। तदर्थं तस्य अन्वाख्यानमपि करोति स्वकीयव्याकरणशास्त्रे। अनया दृष्ट्या स तु भाषाविज्ञानस्य तत्र भावः तस्य पार्श्वे वर्तते। वक्तुं न शक्यते आधुनिकपरिभाषाया पद्धत्यां तथा
पूर्णरूपेण वक्तुं न शक्यते, किन्तु सा प्रवृत्ति तस्य पार्श्वे वर्तते इति वक्तुं शक्यते। अधुना अस्माभिः ध्वनिविज्ञानविषये चर्चा कर्तुं शक्यते। आरम्भतः अष्टाध्याय्यः आरम्भतः सः संस्कृतभाषाया मूलध्वनीनां चर्चां करोति। अक्षरसमाम्ना इति। अयम् अक्षरसमाम्नायः तु तस्य न आसीत्, अयं तु पारम्परिणः, अयं तु समाम्नायः पारम्परिणः। ततः पूर्वं विविधप्रातिशाख्यग्रन्थेषु अक्षरसमाम्नाय आसीत्, किन्तु तत्र यः अक्षराणां क्रमः आसीत् स क्रमः अत्र अष्टाध्याय्यां परिवर्तितः वर्तते। परिवर्तनस्य किं कारणं तत्र आलोचितं भवति महाभाष्ये। किमर्थं वर्णानाम् उपदेशः? वृत्तिसमवायार्थं। का नाम वृत्तिः इत्यादि अनुक्रम्य प्रत्याहारार्थ। तर्हि प्रत्याहारार्थ लाघवेन शास्त्रप्रवृत्त्यर्थ। प्रत्याहार लाघवेन शास्त्रप्रवृत्त्यर्थं। लाघवेन शास्त्रप्रवृत्त्यर्थं प्रत्याहार आवश्यकः। प्रत्याहार नाम संक्षेपकः। तदर्थं पाणिनिना यः क्रमः प्रसिद्धः क्रमः प्रातिशाख्ये आसीत् तस्य परिवर्तनं विहितम्। एतत्तु शास्त्रीयधारा। तत्र 24 वर्णः तत्र स्थापितः। प्रत्याहारः अपि 24 भवन्ति संक्षेपकाः। ते प्रत्याहारः विविध सूत्रेषु विविध आदेशार्थं व्याकरणकार्यार्थं प्रयुक्ताः भवन्ति। किन्तु एतत्तु मया तत्र न गन्तव्यं। यतोहि भवादृशाः विद्वांसः अस्मिन् विषये जागरूकाः अवश्यमेव स्युः। मया तु तत्र ध्वनिविज्ञानस्य का वार्ता अस्ति तदेव वक्तव्यं। तत्र पश्यन्तु भवन्तः, तत्र यः क्रमः अस्ति आदौ स्वरवर्णाः सन्ति। प्रथमतः अयुण रुलुक एवं अयोच हयवरट लण यमवणनं झभाय घड़धस जबगड़दस इति पर्यन्तम्। अस् नाम अयुण इति अकारत आरभ्य जबगड़दस पर्यन्तं ये वर्णाः तत्र आदौ सन्ति ते सर्वे वर्णा घोषवर्णाः। ततः परं ये सन्ति खफ छठ थ चटतब कप सससर फल इति ते तु अघोषवर्णाः। तर्हि घोषाघोषयोः पार्थक्यं किमस्ति? घोषः अघोषः इत्युक्तौ बाह्यप्रयत्नद्वयं। बाह्यप्रयत्नस्य को अर्थः? बाह्यप्रयत्नविषये पतञ्जलिना बहु सम्यक् उक्तमस्ति, यत्तु अधुना भाषाविज्ञाने अपि तत्तु निश्चितमस्ति। बाह्यमिति किं? मुखगह्वरात् बहिः नाम नासिकात् आरभ्य काकलकपर्यन्तं। काकलकतः आरभ्य ओष्ठपर्यन्तं तु अन्तः। ततः बहिः यः भवति स्वरतन्त्रीपर्यन्तं। स्वरतन्त्रीतः आरभ्य नासिकागह्वरपर्यन्तं। नासिकातः आरभ्य स्वरतन्त्रीपर्यन्तं यः मार्गः अस्ति ध्वनि उच्चारणस्य, तत्र यदि घोषः नाम स्वरतन्त्रीद्वयस्य मध्ये यदि प्रवेश निष्कासनपथस्य अवरोधः जायते, किञ्चित् मुख्यरूपेण अवरोधः, तर्हि यः ध्वनि उच्चार्यते स भवति घोषः। यदि अवरोधमुक्तो भवति स भवति अघोषः। तर्हि बाह्यप्रयत्न घोषः, बाह्यप्रयत्न अघोषः। तर्हि घोषाघोषयोर्भेदः आदौ तत्र प्राप्यते। पुनः घोषवर्णेषु अस्माभिः द्रष्टव्यम्। आदौ तु मौलिकस्वरवर्णाः अ इ उ रु लु ए ओ पर्यन्तमपि मौलिकवर्णाः वक्तुं शक्यन्ते। यतोहि तत्र एकार यद्यपि अ इ इति योगेन एकारस्य अ उ योगेन ओकारस्य सन्धिनियमेन भवति, तथापि उच्चारणदृष्ट्या आङ्ग्लभाषया उच्यते मनुप्थम्। यदा अ इ औ उच्यते तत्र मात्राद्वयस्य युगपत्य उच्चारणं भवति। आदौ अ तदनन्तरम् इ। औ इति उच्चारणे आदौ अ तदनन्तरम् उ। किन्तु
ए ओ उच्चारणे तथा न भवति। तर्हि अ इ उ रु लु ए ओ इति मौलिकवर्णः आदौ, ततः परम् अय्यौ। पाणिनिना एकारात् परम् ऐकारः, ओकारात् परम् औकारं न स्थापितं। किमर्थम् इति तत्तु भवद्भिः जानन्ति। एङ् अच् इति तत्र शास्त्रीय नियमः। किन्तु एवो एक विभागे, अय्यौ अपरविभागे, तदर्थं विभाजनं कृतम्। अयुण् रुलुक् एवम् अयौच्। ततः परं हकारस्य द्विधा उच्चारणम्। एतत्तु शास्त्रीयं, तदर्थं प्रथमहकारस्य शास्त्रीयदृष्ट्या अट् प्रत्याहारस्य उपयोगी, पुनः द्वितीयहकारस्य उपयोगः चतुर्षु प्रत्याहारेषु। तद्विषये मया अधुना अनुच्यते, केवल ध्वनिविज्ञानविषये उच्यते। तत्र हकार संस्कृतभाषायां हकारस्तु द्विविधः अस्ति। हकारस्य घोषोच्चारणं भवति, हकारस्यपि अघोषोच्चारणं भवति। ह यदा उच्चार्यते सम्पूर्णतया हसति, तत्र हकारघोषः। यदा कः पृच्छति इति उच्यते, तत्र विसर्जनीयः, जेहेतु हकारस्य अपरः प्रतिरूपो भवति, स तु अघोषः। तर्हि विसर्जनीयरूपविशिष्ट जो हकार, स तु द्वितीयहकार अघोष विभागेषु वर्तते। प्रथमहकारस्य तु घोषे वर्तते। तर्हि ध्वनिविज्ञानदृष्ट्या अपि तत्र अतिसूक्ष्मतया यदि निरूपणं क्रियते, तर्हि द्विविध घोषाघोषयोः हकारयोः तत्र स्थानं दातुं पाणिनिना द्विवारं पठितः हकार इति ध्वनिविज्ञानदृष्ट्या अपि वक्तुं शक्यते। ततः परं हयबरट् लण् यबरळवर्णः न तु व्यञ्जनवर्णः पूर्णरूपेण, न तु स्वरवर्णः। प्रातिशाख्ये ते तु कदाचित् स्वरवर्णरूपेण, कदाचित् व्यञ्जनवर्णरूपेण गृह्यन्ते ते यबरळा। तर्हि ते मध्ये माने व्यञ्जनपूर्ण सम्पूर्ण व्यञ्जनवर्णेभ्यः प्रागेव तेषां स्थितिः भवितुम् अर्हति इति पाणिनिना कल्पितं। तत्र यव भाषाविज्ञानदृष्ट्या, ध्वनिविज्ञानदृष्ट्या इदं तु उच्यते यत् इकार उकारयोः परम्, इकार उकारयोः भवति संवृत्तस्वरौ इकार उकारौ। तर्हि इकार उकाराभ्यां परं यदि किञ्चित् अधिकविवृत स्वराः भवन्ति, तर्हि वस्तुतः उकारयोः यथाक्रमं यकार वकार भवति, किन्तु रकार लकारयोः स्थितिः तु भिन्ना भवति। रकार लकार कदाचित् रकारेण यदा ऋकारः क्रियते, लकारस्य यदा लुकारः क्रियते, तदा अक्षरनिर्माणक्षमता भवति। तर्हि तत्र स्वरवर्णैव तौ वर्णौ व्यवहरत। नाम यव वस्तुतः स्वरवर्णः स्वरवर्णौ व्यञ्जनवर्णौ भवतः, किन्तु रलक्षेत्रेषु व्यञ्जनवर्णौ स्वरवर्णौ जायेत। स्वरवर्णरूपेण सिलाबिक् लिक्विड् इति उच्यते। तर्हि यदा रकार ऋकारत्वेन लकार लुकारत्वेन कदाचित् परिवर्तते, तदानीं व्यञ्जनस्य ह्रस्वभाव अव्यञ्जनस्य स्वरुभावो जायते। तर्हि पाणिनिना येषां चतुर्णाङ्गवर्णानां स्वरवर्णेभ्यः परं पूर्णरूपेण व्यञ्जनवर्णेभ्यः पूर्वम् एते वर्णाः स्थापिताः। ततः परं नासिक्यवर्णानां तत्र उपस्थितिः वस्तुतः प्रत्याहारार्थम् इति वक्तुं शक्यते। तत्र ध्वनिविज्ञानस्य मन्ये तत्र कोऽपि निर्दिष्टमुद्देश्यं नास्ति। ततः परं एते सर्वे वर्गपञ्चमवर्णाः। तेनैव क्रमेण वर्ग चतुर्थ, वर्ग तृतीय, वर्ग द्वितीय, वर्ग प्रथम, अनेन क्रमेण सर्वे स्वरवर्णाः व्यञ्जनवर्णाः तत्र अधिष्ठाः। तत्र कादयो मावसना स्पर्श कोत आरभ्य म पर्यन्तं ये वर्णाः ते तु स्पर्शवर्णाः।
स्पर्शवर्णः कथमुच्यन्ते तस्य उत्तरमपि अस्ति। पश्यन्तु भवन्तः जे पारिभाषिकशब्दाः ध्वनिनाम् एते अन्तस्था, एते ह्रस्व, एते स्वराः, एते व्यञ्जनाः, एते स्पर्शाः, एते अनुनासिकाः, प्रतिशब्दं तस्य स्वकीयं किम् अर्थबोधन, स्वकीय अर्थबोधनक्षमता भवति। नाम अन्वर्थशब्दाः, ते अन्वर्थशब्दाः। एतत्तु अत्यन्तं रुचिरम्, अत्यन्तं वैज्ञानिकं। यथा मया उक्तं विवार विवृत प्रयत्न भवति कश्चन आभ्यन्तर प्रयत्न, किन्तु विवार प्रयत्न भवति बाह्य प्रयत्न। विवृत प्रयत्नस्तु मुखगह्वरे भवति, किन्तु विवार प्रयत्न तु स्वरतन्त्र्यां भवति। तथैव स्पर्शः कुत्र भवति? स्पर्शवर्णः जेतु स्पर्शवर्णः आभ्यन्तरप्रयत्न, तत्र मुखगह्वरे जिह्वाया विविधभागाः सन्ति। अग्रभागः, मध्यभागः, पश्चभागः। तत्तु भवति जिह्वा भवति कर्णं। तर्हि कर्णं यदि स्थानं स्पृशति, किमपि स्थानं स्पृशति, तर्हि ये वर्णाः उत्पाद्यन्ते ते तु स्पर्शवर्णाः स्युः। कण्ठ्यवर्णस्य उच्चारणं तत्र गले भवति। नाम सर्वप्रथमं कुमलतालौ भवति। कुमलतालौ नाम जिह्वाया पश्चभागः किञ्चित् उपरि उत्थितः सन् यदि कुमलतालुं स्पृशति, अनन्तरं वायुं निष्कासयति, तर्हि सर्वे क ख ग घ अकुह विसर्जनीयानां कण्ठ, अकार स्वरः क वर्गीय सर्वे वर्णाः हकारस्य उच्चारणं भवति। अनेन क्रमेण ईषत्स्पृष्ट विवृत संवृत विवृत संवृतयोर्मध्ये किं पार्थक्यं? वस्तुतः सर्वे स्वरवर्णाः विवृता। सर्वे स्वरवर्णाः विवृता, यतोहि मुखम् उद्घाट्य, नाम मुखस्य उद्घाटनं कृत्वा एव अस्माभिः सर्वे स्वरवर्णाः उच्चार्यन्ते। किन्तु तत्र अकारस्य उच्चारणसमये मुखगह्वरस्य आकृतिः क्षुद्रा भवति, तत्र अवरोधः अधिको भवति। तदर्थम् उच्चारणे अकारस्य संवृतता, अकारदृष्ट्या इतर सर्वे वर्णाः विवृताः भवन्ति। तदर्थं विवृतं स्मरणं उत्तमं संवृतं भवति। अकारः संवृतः भवति, इतर सर्वे वर्णाः विवृताः भवन्ति इति उच्चारणे। शास्त्रकार्यार्थं पाणिनिना तदर्थम् अन्तिमसूत्रम् अप्रदत्तं दत्तं। तस्य उद्देश्यं भवति इतः पर्यन्तं यत् मया अकारस्य विवृतम् उक्तमस्ति तत् संवृतं जातम् अधुना। नाम इदं सूत्रं तु असिद्धं भवति इति शास्त्रे तस्य संवृतता तिष्ठेत्, व्यवहारे तु विवृतता तिष्ठति इति। अनया पद्धत्या पाणिनिना शास्त्रीयकार्यं समाहितं। तर्हि तत्र ध्वनिविज्ञानदृष्ट्या मया अक्षरसमाम्नायवत् सर्वेषां वर्णानाम् आलोचनं कृतम्। अनेन क्रमेण विविधबिन्दवः अपि आलोचयितुं शक्यन्ते। तत्र मोर्फोलॉजी रूपविज्ञानं, वस्तुतः व्याकरणशास्त्रं भवति रूपविज्ञानं। तत्र रूपाणि सहस्रशः भवन्ति, धातवः 200 परिमिताः सन्ति, पुनः प्रत्ययः शतशः सन्ति। कस्मिन् अर्थे कः प्रत्ययः कस्मात् धातुः परं भवति तदर्थं महान् प्रयासः कृतः। 10 लकाराः सन्ति। वैदिकलेट् लकारं लेट् लकारस्य विचारः क्रियते। 11 लकाराः सन्ति। प्रतिधातु यदि ये धातवः उभयपदिनः सन्ति, परस्मैपदिनः अपि आत्मनेपदिनः सन्ति, तेषां तु रूपाणां सम्भारो भवति। वस्तुतः समग्र पृथिव्याम् अधुनापि यावत्यः भाषाः सन्ति, सर्वासां भाषाणां मध्ये संस्कृतभाषायाः रूपसम्पत्
रूपसम्पत्तु अतुलनीया भवति। तत्र पाणिनिव्याकरणस्य अपरा एक विधा भवति। भाषाविज्ञानिनः वदन्ति यत् संस्कृतभाषा या तथा तादृशं सामर्थ्यं भवति, संस्कृतव्याकरणस्य तादृशं सामर्थ्यम् अस्ति जनरेटिव ट्रांसफॉर्मेशनल संस्कृत ग्रामर इति। नाम पुनः पुनः तत्र किं जनरेशन शब्द सृष्टि निर्माण क्षमता वर्तते। अधुना अस्माभिः दृश्यते विविध वृत्तपत्रेषु, संवादपत्रेषु, विविध गणमाध्यमेषु नैकेषां शब्दानां, आङ्ग्लीयशब्दानां, जावनिकशब्दानां, उर्दूशब्दानां संस्कृतरूपाणि अपि हिंदी रूपाणि, शुद्ध हिंदी रूपाणि अथवा शुद्ध उत्कलीय रूपाणि, शुद्ध मराठी रूपाणि, शुद्ध गुजराती रूपाणि प्राप्यन्ते। ते शब्दाः वस्तुतः संस्कृतशब्दाः, संस्कृतसमाः, तत्समाः शब्दाः। कथं निर्मीयन्ते ते शब्दाः? ते शब्दाः यद्यपि ये तत्र शब्दनिर्माणं कुर्वन्ति ते संस्कृतव्याकरणाः न सन्ति, किन्तु संस्कृतव्याकरणस्य एतादृशः प्रभावः तेषाम् उपरि वर्तते यत् तेपि स्वकीयबुद्ध्या नैकेषां शब्दानां, शुद्धशब्दानां निर्माणक्षमताम् अर्हन्ति। एतत्तु संस्कृतस्य महत् सामर्थ्यमस्ति। पुनः पुनः जेनरेटिव ट्रांसफॉर्मेशनल ग्रामर। ट्रांसफॉर्मेशनल इत्युक्ते किम् अस्ति? यदि प्रक्रिया साधनं क्रियते, भवति इति रूपस्य साधनार्थम् अस्माभिः धातुः प्रत्ययः परश्च इति क्रमेण प्रायतः 30 सूत्राणां प्रयोगं कृत्वा भवति इति रूपम् अस्माभिः निर्मीयते। तद्वत् अपरेषां कृदन्तशब्दानां, सुबन्तशब्दानां निर्माणं भवति। तर्हि सर्वथा यथा अग्रे अस्माभिः साधनक्रियायां गच्छामः तत्र प्रतिपदं किमपि परिवर्तनं क्रियते, अन्ततो गत्वा सिद्धरूपं प्राप्यते। तर्हि भाषाविज्ञानदृष्ट्या पाणिनिव्याकरणं भवति जेनरेटिव ग्रामर, ट्रांसफॉर्मेशनल ग्रामर। नाम यावत्पर्यन्तं पाणिनिव्याकरणं तिष्ठति अहं मन्ये तावत्पर्यन्तं संस्कृतभाषा कदापि न म्रियेत। यतो हि डिकोडिंग, एन्कोडिंग, डिकोडिंग, डिकोडिंग पद्धति अस्माभिः ज्ञातं स्यात् तर्हि पाणिनिव्याकरणस्य प्रायतः 400 सूत्राणां साहाय्येन अस्माभिः पुनः संस्कृतभाषायाः निर्माणं कर्तुं शक्यते इति मम विश्वासः। तर्हि सीमित अस्मिन् अवधौ वस्तुतः अयं विषयः महान् अस्ति। केवलं फोनोलॉजी नाम केवलं ध्वनिविज्ञानं, केवलं रूपविज्ञानं, पाणिनीयरूपविज्ञानं, केवलम् अर्थविज्ञानम् इत्यादि पृथक्शः अपि चर्चा कर्तुं शक्यते। सामान्यरूपेण मया विषयस्य अत्र प्रतिपादनं कृतं। स्थायीपडाकन्यायेन केवलं ध्वनिविज्ञानविषये किमपि उक्तम्। अहं तु आत्मानं धन्यं मन्ये, मया पूर्वम् उक्तं। यतो हि भवन्तः एतादृशः सुयोगः मम कृते अद्य कारितः। तर्हि सर्वेषां पुनः कृतज्ञतां विज्ञापयामि। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत् इति साम्।